ఓం మహాప్రాణదీపం శివం శివం మహంకారరూపం శివం శివం महासूर्यचन्द्रादिनेत्रं पवित्रं महागाढतिमिरातकं सौरगात्रं महाकान्तिबीजं महादेव्यतेजं भवानी समेतं भजे मंजुनाथं नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च भवधराय च भजे मंजुनाथं शिवं शिवं अद्वैत भक्त अर्धनारीश्वरं भुजगभुजङ्गमं चतुर्दशिजङ्गमं पञ्चभूतात्मकं षट्शत्रुनाशकं सप्तस्वरेश्वरं नवरस मनोहरं दशदिशाशु विमलम् एकादशोज्ज्वलम् एकनाथेश्वरं प्रस्तु शिवशङ्करं प्रणतजनकिङ्करं दुर्जनभयङ्करं सज्जनशुभङ्करं हरिभवतारकं प्रकृतिविभवतारकं भुवनभव्यभवनायकं भाग्यात्मकं रक्षकं ईशं सुरेशं दुषेशं परेशं नटेशं गौरीशं गणेशं नमो हराय जसरहराय शिवं शिवं भजे मंजुनाथं शिवं शिवं धम धम डम धम डम धम डम धम गंगादिनाद नवतांडवादंबर धद्दिम्मि धगदिम्मि दिद्दिम्मि दिमि दिम्मि संगीत साहित्य सुमन सुंदरं सोमनाथेश्वरं श्रीशैलमन्दिरं श्रीमल्लिकार्जुनम् उज्जयिनीपुरमहाकालेश्वरं वैद्यनाथेश्वरं महाभीमेश्वरं नमललिङ्गेश्वरं भावलिङ्गेश्वरं काशविश्वेश्वरं परमलिङ्गेश्वरं त्र्यम्बकेश्वरं नागलिङ्गेश्वरं अचिंतं अमोघं